श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिशोर्वतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरि। आकाशराट्सुतानादा आत्मानां मे सदावतु देवदेवोत्तमोपाया देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु माङ्गाम्बाजानीश्वरः पालेयान् मां सदा कर्म साफल्यं नः प्रयच्छतु। ययेतवज्रकवचं ममेदं वेङ्कटे स्थितो सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। इति मार्कण्डेय उवाच। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्।